जय श्री कृष्ण। दशमः सर्गः। तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितम् अवेक्षमाणो हनुमान् ददर्श शयनासनं धान्तकाञ्चनचित्राङ्गैः वैडूर्यैश्च वरासनैः महार्हास्तरणोपेतैः उपपन्नं महाधनैः जातरूपपरिक्षिप्तं चित्रभानुसमप्रभम् अशोकमालाविततं ददर्श परमासनं तस्य चैकतमे देशे सौग्र्यमालाविभूषितं ददर्श पाण्डुरं छत्रं ताराधिपतिसन्निभम् वालव्यजनहस्ताभिः वीज्यमानं समन्ततः गन्धैश्च विविधैर्जुष्टं वरधूपेन धूपितम् परमास्तरणास्तीर्णम् आविकाञ्जिनसंवृतं दामभिर्वरमाल्यानां समन्तादुपशोभितम् तस्मिन् जीमूतसङ्काशं प्रदीप्तोत्तमकुण्डलं लोहिताक्षं महाबाहुं महारजतवाससं लोहितेनानुलिप्ताङ्गं चन्दनेन सुगन्धिना सन्ध्यारक्तमिवाकाशे तोयधं सतडिद्घणम् वृतमाभरणैर्दिव्यैः सुरूपं कामरूपिणं सवृक्षवनगुल्माढ्यं प्रसुप्तमिव मन्दरम् क्रीडित्वोपरतं रात्रौ वराभरणभूषितं प्रियं राक्षसकन्यानां राक्षसानां सुखावहम् पीत्वाप्युपरतं चापि ददर्श स महाकपिः भास्वरे शयने वीरं प्रसुप्तं राक्षसाधिपं निःश्वसन्तं यथा नागं रावणं वानरर्षभः आसाद्य परमोद्विग्नः सोपासर्पत्सुभीतवत् अथारोहणमासाद्य वेदिकान्तरमाश्रितः सुप्तं राक्षसशार्दूलं प्रेक्षते स्म महाकपिः शुशुभे राक्षसेन्द्रस्य स्वपतः शयनोत्तमं गन्धहस्तिनि संविष्टे यथा प्रस्रवणं महत् काञ्चनाङ्गदनद्धौ च ददर्श स महात्मनः विक्षिप्तौ राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमौ ऐरावतविषाणाग्रैः आपीडनकृतव्रणौ वज्रोल्लिखितपीनांसौ विष्णुचक्रपरीक्षथौ पीनौ समसुजातांसौ सङ्गतौ भलसंयुतौ सुलक्षणनखाङ्गुष्ठौ स्वङ्गुलीतललक्षितौ संहतौ परिघाकारौ वृत्तौ करिकरोपमौ विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षाविवोरघौ शशक्षतजकल्पेन सुशीतेन सुगन्धिना चन्दनेन परार्घ्येण स्वनुलिप्तौ स्वलङ्कृतौ उत्तमश्रीविमृदितौ गन्धोत्तमविभूषितौ यक्षपन्नः गन्धर्वदेवदानवराविणौ ददर्श स कपिस्तस्य बाहुशयनसंस्थितौ मन्दरस्यान्तरे सुप्तौ महाहीरुषिताविव
ताभ्यां सपरिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः शुशुभे चलसङ्काशः शृङ्गाभ्यामिव मन्दरः चूतपुन्नाः सुरभिर्वकुलोत्तमसंयुतः मृष्टान्नरससंयुक्तः पानगन्धपुरःसरः तस्य राक्षसराजस्य निश्चक्राममहामुखात् शयानस्य विनिश्वासः पूरयन्निव तद्गृहम् मुक्तामणिविचित्रेण काञ्चनेन विराजितं मुकुटेनापवृत्तेन कुण्डलोज्ज्वलिताननम्. Thanks for watching. Let's continue the spiritual journey. Jai Shri Krishna.